ओम श्री गणेशाय नमः। अथ श्री विष्णुपूजा स्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्ममुष्णुं मायापुरे हृदयपङ्कजसन्निविष्टां श्रद्धानदी विमलचित्तजलाभिषिक्तां नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिःशान्तं सर्वलोकान्तरस्थं मोङ्कारारोग्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। करपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्विता। पादोतकं ते परिकल्पयामि पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मीधरणी समन्विता। ब्रह्मेन्द्ररुद्राग्निमुनीन्द्रसेव्या पादारविन्दाम्बुदसन्निभाङ्गं अर्घ्यं गृहाणाश्रितपारिजात श्रिया सहाम्भोजलदायताक्षा। तीर्थोदकं गङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाणदेवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्रं राकेन्दुनीकाशमुखारविन्दं दत्तं मया चाचमनं गृहाणं श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकैः काञ्चन कुम्भसंस्थै सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाणं पादाब्जनिष्ठ्योत्तनदीप्रवाहं मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंश्रितं कामधेनोः समद्भूतं देवर्षि पितृतृप्तिदां पयोददामि देवेश स्नानार्थं प्रतिगृह्यतां चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम् आज्यं सुराणामाहारं माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम् सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वरं। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाणं मायाबलप्रावृतदिव्यरूपं सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्यूतमनेकरत्नं गृहाण तदत्प्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकरदमचन्दनानि काश्मीरसंयोजितगन्धसारेः विलेपनं स्वीकुरु देवदेव। श्रीदेवि वक्षोजविलेपनाङ्गं श्रीगन्धं चन्दनोन्मिश्रं कर्पूरेण ससंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतां। सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि
सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद केयोरकटके चैव हस्ते चित्राङ्गुलीयकम् माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तमा श्रीखण्डलाक्षासितकाष्ठदिव्या कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दनदेवदारो मासीनखं शैलजपूजिकाश्च काकागुरुप्रचुरगुग्गुलगन्धधूपैर्नानाविधैः सुरभितेः खलु धूप्यमानेः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयदयां कुरु लोकनाथ सूर्येन्दुकोटिप्रभ वासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्गे धर्मप्रदीपान् कुरु दीप्यमानान् स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः। अथ श्री महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजं दैत्यारे कामजनकं सर्वकामफलप्रदं महावराह गोविन्दं महायज्ञस्वरूपकं महाविष्णो ध्रुवेशाद्यं जगदुत्पत्तिकारणं मत्स्यावतारे देवानाम् उद्धाराधाररूपकं सत्यव्रतधराधीशं मत्स्यरूपाय ते नमः जयाकूपारदैत्यारे सुरकार्यसमर्पकम् अमृताप्तिकरेशानं कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थं मादिशूकररूपधृकम् मह्युद्धारकृतोद्योगं कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीयोषाम् उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्त
भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेर्मुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुराः नोपसर्गान् वेताला न ग्रहा ब्रह्मराक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुचुर्वृषाकपिं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् आराधयामि मणिसन्निभमात्ममुष्णों मायापुरे हृदयपङ्कजसन्निविष्टां श्रद्धानदी विमलचित्तजलाभिषिक्तां नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिःशान्तं सर्वलोकान्तरस्थं मोङ्कारारोग्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि करपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्विता पादोतकं ते परिकल्पयामि पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मीधरणी समन्विता ब्रह्मेन्द्ररुद्राग्निमुनीन्द्रसेव्या पादारविन्दाम्बुदसन्निभाङ्गा अर्घ्यं गृहाणाश्रितपारिजाता श्रियाः सहाम्भो जलदायताक्षा तीर्थोदकं गङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाणदेवेश यथाक्रमेण आकल्पसंशोभितदिव्यगात्रं राकेन्दुनीकाशमुखारविन्दं दत्तं मया चाचमनं गृहाणं श्रीकेशवानन्तधरारिदारिन् तीर्थोदकैः काञ्चन कुम्भसंस्थैः
सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदीप्रवाह मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तां श्रीखण्डमिश्रं कुसुमादिसंसृतां कामधेनोः समदभूतां देवर्षि पितृतृप्तिदां पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां चन्द्रमण्डलसङ्काशां सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम् आज्यं सुराणामाहारं माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम् सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर इक्षुदण्ड समुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूपं सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्यूतमनेकरत्नं गृहाण तद्वत्प्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु कस्तूरिकाकरदमचन्दनानि काश्मीरसंयोजितगन्धसारेः विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षोजविलेपनाङ्गं श्रीगन्धं चन्दनोन्मिश्रं कर्पूरेण ससंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतां सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद केयोरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्षासितकाष्ठदिव्यां कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दनदेवदारो मासीनखं शैलजपूजिकाश्च काकागुरुप्रचुरगुग्गुलगन्धधूपैर्नानाविधैः सुरभितैः खलु धूप्यमानेः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयदयां कुरु लोकनाथ सूर्येन्दुकोटिप्रभ वासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्गे धर्मप्रदीपान् कुरु दीप्यमानान् स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः अथ श्री महाविष्णुस्तोत्रम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजं दैत्यारे कामजनकं सर्वकामफलप्रदं
महावराह गोविन्द महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे देवानाम् उद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपारदैत्यारे सुरकार्य समर्पक अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिशूकररूपधृक् मह्युद्धारकृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीयोषां उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेर्मुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुराः नोपसर्गान् वेताला न ग्रहा ब्रह्मराक्षसाः न रोगा वातिकः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःख
सुखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुचुर्वृषाकपिं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्ममुष्णुं मायापुरे हृदयपङ्कजसन्निविष्टां श्रद्धानदी विमलचित्तजलाभिषिक्तां नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिःशान्तं सर्वलोकान्तरस्थं मोङ्कारारोग्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। करपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्विता। पादोतकं ते परिकल्पयामि पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मीधरणी समन्विता। ब्रह्मेन्द्ररुद्राग्निमुनीन्द्रसेव्या पादारविन्दाम्बुदसन्निभाङ्गा अर्घ्यं गृहाणाश्रितपारिजात श्रिया सहाम्भोजलदायताक्षा। तीर्थोदकं गङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाणदेवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्रं राकेन्दुनीकाशमुखारविन्दं दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकैः काञ्चन कुम्भसंस्थैः सुवासितैर्देवसुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदीप्रवाहं मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंश्रितं कामधेनोः समद्भूतं देवर्षि पितृतृप्तिदां पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम् आज्यं सुराणामाहारं माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम् सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूपं सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्यूतमनेकरत्नं गृहाण तद्वत्प्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकरदमचन्दनानि काश्मीरसंयोजितगन्धसारेः विलेपनं स्वीकुरु देवदेव। श्रीदेवि वक्षोजविलेपनाङ्गं श्रीगन्धं चन्दनोन्मिश्रं कर्पूरेण ससंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतां। सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः
बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद। केयोरकटके चैव हस्ते चित्राङ्गुलीयकम् माणिक्योल्लासि मुकुटम् कुण्डले हारशोभितम् नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तमा श्रीखण्डलाक्षासितकाष्ठदिव्या कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दनदेवदारो मासीनखं शैलजपूजिकाश्च काकागुरुप्रचुरगुग्गुलगन्धधूपैर्नानाविधैः सुरभितैः खलु धूप्यमानेः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयदयां कुरु लोकनाथ सूर्येन्दुकोटिप्रभ वासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्गे धर्मप्रदीपान् कुरु दीप्यमानान् स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः। अथ श्री महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजं दैत्यारे कामजनकं सर्वकामफलप्रदं महावराह गोविन्दं महायज्ञस्वरूपकं महाविष्णो ध्रुवेशाद्यं जगदुत्पत्तिकारणं मत्स्यावतारे देवानाम् उद्धाराधाररूपकं सत्यव्रतधराधीशं मत्स्यरूपाय ते नमः। जयाकूपारदैत्यारे सुरकार्यसमर्पकम् अमृताप्तिकरेशानं कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थं मादिशूकररूपधृकं मह्युद्धारकृतोद्योगं कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीयोषाम् उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः।
म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादद्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेर्मुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुराः नोपसर्गान् वेताला न ग्रहा ब्रह्मराक्षसाः न रोगा वातिकाः पेत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुचुर्वृषाकपिं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् आराधयामि मणिसन्निभमात्ममुष्णों मायापुरे हृदयपङ्कजसन्निविष्टां श्रद्धानदी विमलचित्तजलाभिषिक्तां नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिःशान्तं सर्वलोकान्तरस्थं मोङ्कारारोग्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि करपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्विता पादोतकं ते परिकल्पयामि पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मीधरणी समन्विता ब्रह्मेन्द्ररुद्राग्निमुनीन्द्रसेव्या पादारविन्दाम्बुदसन्निभाङ्गं अर्घ्यं गृहाणाश्रितपारिजात श्रियाः सहाम्भो जलदायताक्ष्यं तीर्थोदकं गङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाणदेवेश यथाक्रमेण आकल्पसंशोभितदिव्यगात्रं
राकेन्दुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन् तीर्थोदकैः काञ्चन कुम्भसंस्थै सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदीप्रवाह मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समदभूतं देवर्षि पितृतृप्तिदां पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम् आज्यं सुराणामाहारं माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम् सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूपं सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्योतमनेकरत्नं गृहाण तदत्प्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु कस्तूरीकाकरदमचन्दनानि काश्मीरसंयोजितगन्धसारेः विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षोजविलेपनाङ्गं श्रीगन्धं चन्दनोन्मिश्रं कर्पूरेण ससंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतां सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद केयोरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्षासितकाष्ठदिव्यं कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दनदेवदारो मासीनखं शैलजपूजिकाश्च काकागुरुप्रचुरगुग्गुलगन्धधूपैर्नानाविधैः सुरभितैः खलु धूप्यमानेः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयदयां कुरु लोकनाथ सूर्येन्दुकोटिप्रभ वासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्गे धर्मप्रदीपान् कुरु दीप्यमानान् स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः अथ श्री महाविष्णुस्तोत्रम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः
देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द महायज्ञस्वरूपक महाविष्णो ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतारे देवानाम् उद्धाराधाररूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपारदैत्यारे सुरकार्यसमर्पक अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिशूकररूपधृक् मह्युद्धारकृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महीयोषां उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादद्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेर्मुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुराः नोपसर्गान् वेताला न ग्रहा ब्रह्मराक्षसाः न रोगावातिकः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः
किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्।